ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिगतमो मनः यद्भक्त्या पुण्डरीकाक्षं सवैरच्छेन रसः परमं यो महतेज परमं यो महत्तरः परमं यो महद्ब्रह्म परमं यो परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो मे अभिधा यतः सर्वाणि भूतानि भवद्व्याधियुगाकले यस्मिन् च प्रलयं यान्ति पुनरेवैव नश्यते तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुनामसहस्रमे शृणु पापभयावहम् यानि नामानि गौराणि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषीणां सहस्रस्य वेदव्यासो महामुनिः छन्दोनिष्ठप्रदा देवो भगवान् देवकीसुरः अमृतां सुप्तमो మనం వెంకటేశ్వర గారు विष्णुं कृष्णं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेक रूप दैत्याङ्गं नमामि पुरुषोत्तमम् अस्य श्री विष्णु दिव्य सहस्रनाम स्तोत्र महामन्त्रस्य श्री वेदव्यासो भगवान् श्री अनुष्ठुप्छन्दः श्री महाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतां सुद्भवो भागवती बीजम् देवकी नन्दन षष्ठे शक्तिः